शिवद्वादश नामस्तोत्रम् प्रथमं तु महादेवो द्वितीयस्तु महेश्वरः तृतीयं शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः श्रुतः ईश्वरो नवमो ज्ञेयः दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिशन्यं ह्य पठे नरः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमं तु महादेवो द्वितीयस्तु महेश्वरः तृतीयं शङ्करो ज्ञेयं चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयः दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते द्वादशैतानि नामानि त्रिशन्यं ह्य पठे नरः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। प्रथमं तु महादेवो द्वितीयं तु महेश्वरः तृतीयः शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठं कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयं दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। प्रथमं तु महादेवो द्वितीयस्तु महेश्वरः तृतीयः शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयं दशमः पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। प्रथमं तु महादेवो द्वितीयं तु महेश्वरः तृतीयं शङ्करो ज्ञेयं चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयं दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। प्रथमं तु महादेवो द्वितीयस्तु महेश्वरः तृतीयं शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयः दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। प्रथमं तु महादेवो द्वितीयस्तु महेश्वरः चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयं दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। प्रथमं तु महादेवो द्वितीयस्तु महेश्वरः तृतीयं शङ्करो ज्ञेयः चतुर्थो वृषभध्वजः पञ्चमं कृत्तिवासश्च षष्ठः कामाङ्गनाशनः सप्तमो देवदेवेशः श्रीकण्ठश्चाष्टमः स्मृतः ईश्वरो नवमो ज्ञेयं दशमं पार्वतीपतिः रुद्र एकादशश्चैव द्वादशः शिव उच्यते। द्वादशैतानि नामानि त्रिशन्यं ह्य पठे नरः मुच्यते सर्वपापेभ्यो रुद्रलोकं स गच्छति। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय।